सधर्मम् अपिचापेक्ष न विकम्पे पुनरसि धर्माद्विभूतहं न क्षत्रियस्य न विद्यते। ॐ नमो भगवते वासुदेवाय स्वाहा। जगच्छया प्रपन्नं सर्वदारम् उपाधिकं सुखिन कुत्र्यपाचलवन्ति बुद्धमिद्दिशम्। ॐ नमो भगवते वासुदेवाय स्वाहा। अथ चेत्तमं धर्मं सङ्ग्रामं न करिष्यसि ततः सधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। ॐ नमो भगवते वासुदेवाय स्वाहा। अकीर्तिं चापि भूतानि कथय सन्ति ते अव्ययं सम्भावितस्य चा कीर्तिरहनागतिरिच्छति। ॐ नमो भगवते वासुदेवाय स्वाहा। भयाग्रन दुःकरतं वंशं तं ममारतः येषां तत्त्वं बहुमत भूत्वा गच्छसि लाघवम्। ॐ नमो भगवते वासुदेवाय स्वाहा। अव्यक्तवादं च बहु भविष्यन्ति तवाहितः निन्दन्तं तव सामर्थ्यं तत्र दुःखतरं न किम्। ॐ नमो भगवते वासुदेवाय स्वाहा। अथवा प्राप्स्यसि सर्वं जित्वा वा भोक्ष्यसे मयि तस्मादुत्तिष्ठ कौन्तेय दुःखाय कृते निश्चयः। ॐ नमो भगवते वासुदेवाय स्वाहा। शोक दुःख समकृत्य लाभ लाभ जय जय तत दुःखाय दुःखस्य पापम् अवाप्स्यसि। ॐ नमो भगवते वासुदेवाय स्वाहा। एषा ते गीता सङ्गे बुद्धि भुजति भक्ता दुःख जयापात कर्म बन्धं प्रहास्यसि। ॐ नमो भगवते वासुदेवाय स्वाहा। निरभिक्तमनसो हस्ति तत्त्वपाय न विद्यते स्वल्पमापस्य कर्मस्य कायते महतद्भवत्। ॐ नमो भगवते वासुदेवाय स्वाहा। व्यवसायिका बुद्धिरिति कुरुनन्दनं बहुशतहनं तस्य बुद्धिः व्यवसायिनम्। ॐ नमो भगवते वासुदेवाय स्वाहा। दामिमं पुष्पितं वाचं प्रपद्यन्ते विपश्चितं वेदवादरतापात्तमन्न ॐ नमो भगवते वासुदेवाय स्वाहा। नमो भगवते वासुदेवाय स्वाहा। त्रयोगुण विषय वेदा निष्ठिगुण भवार्जुन नित्य नित्य सप्तस्थ नित्य किममात्मवान्। ॐ नमो भगवते वासुदेवाय स्वाहा। भवानर्थं गोपाले सर्वतः संस्कृतं सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। ॐ नमो भगवते वासुदेवाय स्वाहा। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भूर्मा ते सङ्गोऽस्त्वकर्मणि। ॐ नमो भगवते वासुदेवाय स्वाहा। योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध सिद्धो समभूत समत्वं योग उच्यते। ॐ नमो भगवते वासुदेवाय स्वाहा। गुरुण अवरं कर्म बुद्धि योगात् धनञ्जय बुद्धौ शरणम् अन्विच्छ कृपणा फलहेतवः। ॐ नमो भगवते वासुदेवाय स्वाहा। बुद्धियुक्तो जहाति उभे सुचित दुष्कृति तस्मात् योगाय युज्यस्व योगो कर्मसु कौशलम्। ॐ नमो भगवते वासुदेवाय स्वाहा। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ता पदं गच्छन्ति अनामयम्। ॐ नमो भगवते वासुदेवाय स्वाहा। जगते वासुदेवाय स्वाहा। सति कर्माते जगत् शाश्वती निश्चलं समाधान बुद्धि सदा योगमवाप्स्यसि। ॐ नमो भगवते वासुदेवाय स्वाहा। अर्जुनोवाच सर्वं पार्थ मनोगतम् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञः। ॐ नमो भगवते वासुदेवाय स्वाहा। दुःखेषु ॐ नमो भगवते वासुदेवाय स्वाहा। सर्वत्र भिन्नहस्त तत्तत्त शुभाशुभं नाभिनन्दति न।